अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। नवम राष्ट्रिय सुरक्षा रणनीति सम्मेलनस्य अद्य अस्ति द्वितीयम् अन्तिमं च दिनम्। वायवीय प्रणाली सम्बद्धानां समस्यानाम् अथ सामुद्रिकार्थव्यवस्था सुरक्षा सन्निवेशेषु महत्वपूर्णेषु विषयेषु समाचर्येत विचारः। विदेश मंत्री डॉक्टर एस जयशंकरः अथ रष्या देशस्य राष्ट्रपतिः व्लादिमीर् पुतिन् इत्येषः मिलितवन्तौ। नेतृद्वयेन कृता द्विपक्षीय सम्बन्धानां सुदृढीकरणपरेषु उपायेषु चर्चा। झारखण्डे वर्धितं गतं झारखण्ड मुक्ति मोर्चा इति पक्षतः छात्राणां ताडन प्रकरणम्। घटनायाः विरोधे भाजपा इत्येतस्य दलस्य सञ्चेतना। पञ्जीकुर्वन्तु प्राथमिकीम् उत करिष्यति न्यायाधिकारिणः परिवेष्टनम्। मुख्य निर्वाचनायुक्तस्य ज्ञानेशकुमारस्य उत्तरप्रदेश यात्रायाः द्वितीयं दिनं लखनऊ नगरे मतदानकेन्द्रस्तरीयाधिकारिभिः समं कुर्यात् संवादम् असौ। वर्धमाने पश्चिमैष्या संघर्षमध्ये संयुक्तराज्यामेरिका देशेन ईरान देशम् आलक्ष्य इतोपि स्थापितः प्रतिबन्धः। इकोनॉमिक डी-डे इत्येतां घोषणाम् ईरान देशस्य वाणिज्यिकसहभागिभ्यः अपि संयुक्तराज्यामेरिका देशेन प्रदत्ता सञ्चेतना। अपि च कोलंबो निकष क्रिकेट श्रृंखलायां श्रीलंकादलं विरुध्य प्रबलस्थित्यां भारतम्। अद्य भवेत् तृतीय दिनस्य स्पर्धा। द्वितीये दिने प्रथमपाल्यां भारतेन 3,500 धावनाङ्काः समर्जिताः। तावत् श्रीलंकादलेन क्रीडकद्वयस्य हानिपुरस्सरं समर्जिताः 8 धावनाङ्काः। साम्प्रतं वार्ताः विस्तरेण। केन्द्रीय गृहमन्त्रिणः अमितशाहस्य अध्यक्षतायां नवदिल्ल्यां जायमानस्य नवक्रमिकस्य ऐषमः राष्ट्रिय सुरक्षा रणनीतिपरस्य सम्मेलनस्य अद्य द्वितीयम् अन्तिमं च दिनम् अस्ति। तावत् अद्य सम्मेलने ड्रोन इत्येतेन यन्त्रेण सम्बद्धे प्रसङ्गे अथ अन्यासु विमानप्रणालीषु अपि चर्चा जायेत। इतः पूर्वं गतदिने सम्मेलनस्य प्रथमे दिने अमितशाहः सुरक्षाभिकरणानां विरुद्धं कठोरकार्यजातस्य निर्देशं प्रदत्तवान्। द्विदिवसात्मके सम्मेलने एतस्मिन् देशस्य 850 संख्याकाः अधिकारिणः अथ विशेषज्ञाः भागं स्वीकुर्वन्ति। ध्यातव्यमस्ति यत् सम्मेलने राष्ट्रियसुरक्षासम्बद्धेषु महत्वपूर्णेषु प्रकरणेषु चर्चाः जायमानाः सन्ति। मॉस्को नगरे विदेशमन्त्री डॉक्टर एस जयशंकरः रष्या देशस्य राष्ट्रपतिं व्लादिमीर् पुतिन् इत्येतं मिलितवान्। एस जयशंकरः प्रधानमन्त्रिपक्षतः राष्ट्रपतये पुतिन् इत्येतस्मै शुभकामनाः प्रदत्तवान्। मेलनावधौ उभयोः देशयोः मिथः व्यापारोर्जा परमाणु सहयोगार्थिकसम्बन्धेषु चर्चा जाता। जयशंकरः अत्रावधौ अभिव्यक्तवान् यत् भारत रष्या देशयोः आर्थिकसहयोगे महत्वपूर्ण वृद्धिः समङ्कितं गता। केन्द्रीय वाणिज्योद्योगमन्त्री पीयूष गोयलः जापान देशस्य टोक्यो नगरं गतः अस्ति। अत्रान्तरे केन्द्रीयमन्त्री नागोया ओसाका स्थलयोः यात्रां समाचर्य भारतस्य सर्वतः बृहत्तमस्य वाणिज्यिकप्रतिनिधिमण्डलस्य नेतृत्वं करोति। एतस्मिन् व्यापारिके प्रतिनिधिमण्डले 200 अपि अधिकं व्यापारिप्रतिनिधयः सम्मिलिताः सन्ति। ये हि खलु विनिर्माण सूक्ष्म लघु मध्योद्योगं समेत्य स्वच्छोर्जा लौह वित्तीय सेवा स्वास्थ्य सेवादिभिः विभिन्नैः क्षेत्रैः सम्बद्धाः सन्ति। तत्रैव पीयूष गोयलेन भारत जापान देशयोः प्रतिनिधयः अपि सम्बोधिताः। तेन कथितं यत् भारतस्य गृहगतः व्यापारः बृहत्तमः अस्ति, यद्धि जगतः कृते स्वीयानि द्वाराणि उद्घाटयति।
केन्द्रीयमन्त्रिणा जपान देशस्य प्रतिनिधयः भारते निवेशं कर्तुं निमन्त्रिताः। झारखंड राज्ये झारखंड मुक्ति मोर्चा इति पक्षतः छात्राणां ताडनप्रकरणं वर्धितं गतम्। एतस्याः घटनायाः विरोधे भाजपा इत्येतस्य दलस्य सञ्चेतना प्रकाशितं गता। दलेन कथितं यत् प्राथमिकीं पञ्जीकुर्वन्तु उत न्यायाधिकारिणः परिवेष्टनं वयं करिष्यामः इति। कांग्रेस दलस्य नेता राहुल गान्धी मनुस्मृति ग्रन्थं समाश्रित्य आपत्तिपरं वक्तव्यं प्रकाशितवान्। एतस्मिन् विषये राजनीतिकः विवादः संवर्धितः। उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः राहुल गान्धी द्वारा प्रकाशितं मनुस्मृतिपरं वक्तव्यम् आलक्ष्य कठोरं वाक्प्रहारं कृतवान्। रायबरेली नगरे कार्यक्रमं सम्बोधयन् योगी आदित्यनाथः आरोपितवान् यत् राहुल गान्धी उत्तरप्रदेशस्य भारतस्य च अपमानम् अकरोत् इति। राजधान्यां लखनऊ नगर्यां राज्यस्तरीयस्य रसोइया सम्मान समारोह इत्याख्यस्य भव्यम् आयोजनम् अभवत्। एतस्मिन् कार्यक्रमे मुख्यमन्त्री योगी आदित्यनाथः तत्र मुख्यातिथित्वेन सम्मिलितः अभवत्। अत्रावसरे मुख्यमन्त्री योगी आदित्यनाथः प्रदेशस्य 11 संख्याकेभ्यः पाचकेभ्यः तेषाम् उत्कृष्टसेवाभ्यः सम्मानं प्रदत्तवान्। कार्यक्रमे हि एतस्मिन् प्रायशः 1500 संख्याकाः पाचकाः भागं गृहीतवन्तः। प्रशासनस्य अस्याः योजनायाः अन्तर्गतं राज्यस्य भूयोपि 3.5 लाख संख्याकेभ्यः मिड डे मील अर्थात् मध्याह्न भोजनपाचकेभ्यः राशिरहितानि चिकित्सापत्राणि प्रदत्तं गतानि। अत्रान्तरे योगी आदित्यनाथः कार्यक्रमं सम्बोधयन् कांग्रेस समाजवादी पार्टी इत्यनयोः दलयोः वाक्प्रहारं कृतवान्। तत्रैव उत्तरप्रदेशे आगामी वर्षस्य विधानसभा निर्वाचनस्य सज्जताः निर्वाचनायोगेन तीव्रीकृताः। मुख्यनिर्वाचनायुक्तः ज्ञानेशकुमारः स्वयात्रायाः अन्तिमे दिने भूयोपि 500 संख्याकैः BLO इत्येतैः अधिकारिभिः समम् अद्य संवादं कुर्यात् अथ तत्र निर्वाचनप्रक्रियाः प्रभाविनः कर्तुं तत्र चर्चामपि साधयेत्। राजधान्याः दिल्ल्याः तालकटोरा इत्याख्ये क्रीडाङ्गणे सन्त शिरोमणि श्री गुरु रविदास महाराज इत्येतस्य 650तम्याः जयन्त्याः उपलक्ष्ये भव्यः समारोहः आयोजितं गतः। समरसता संकल्पाभियानस्य अन्तर्गतम् आयोजितं पावन माटी कलश इत्येतत् सम्बद्धं वन्दन वितरण कार्यक्रम इत्येतं सम्बोधयन् भारतीय जनता पार्टीति दलस्य राष्ट्रीय अध्यक्षः नितिन नवीनः विपक्षमालक्ष्य वाक्प्रहारं कृतवान्। एतस्मिन् अवसरे असौ उक्तवान् यत् वन्दे मातरम् इत्येतेन गीतेन देशस्य स्वतन्त्रतायाः आधारशिला संस्थापिता। तस्यैव गीतस्य साम्प्रतं केचन जनाः अपमानं कुर्वन्ति इति। जिस वंदे मातरम ने इस देश के आज़ादी की नींव रखी, हमारे बलिदानियों के लिए वीर गान बने, उस वंदे मातरम को भी अपमानित करने का काम इस देश के लोग अभी भी कुछ लोग कर रहे हैं। लेकिन मैं कहता हूं उन लोगों को कि ये देश की मिट्टी में इतनी ताकत है कि जब लोधी और जैसे लोग, सिकंदर जैसे लोगों के मन का परिवर्तन हो सकता है, तो आने वाले समय में इस देश की मिट्टी की ताकत इतनी है, जिन्होंने वंदे मातरम का अपमान किया है उनके मन मस्तिष्क का भी बदलाव भारत की जनता करके देगी। नवदिल्ल्याः इंडिया हैबिटेट सेंटर इत्यत्र गतदिने प्रधानमंत्री सूक्ष्म खाद्य प्रसंस्करणोद्यम औपचारिकीकरण सम्मेलनस्य आयोजनम् अभवत्। सम्मेलनस्य उद्घाटनं केन्द्रीय खाद्य प्रसंस्करणोद्योग मन्त्री चिराग पासवानः कृतवान्। द्विदिनात्मके एतस्मिन् सम्मेलने समेषां राज्यानाम् अथ केन्द्रशासितप्रदेशानां 400 उद्यमिनः, विशेषज्ञाः, हितधारकाः च सहभागितां कृतवन्तः।
अत्रान्तरे केन्द्रीय मन्त्री खाद्य प्रसंस्करणे नवाचार प्रविधेः प्रयोगस्य आवश्यकतां सविशेषं प्रतिपादितवान्। मेरे प्रधानमंत्री की सोच है, उनका सपना है कि इवेंचुअली भारत अपने आप को एक ग्लोबल फूड बास्केट के तौर पर दुनिया के सामने प्रस्तुत करे, और ये संभव है। ये हमारे में सामर्थ्य है, हमारे पास उत्पादन इतना है कि हम अपनी खाद्य ज़रूरतों को पूरा करते हुए देश दुनिया की खाद्य ज़रूरतों पर हम लोग नज़र रख सकते हैं। पर उसके लिए ज़रूरत है प्रसंस्करण को बढ़ावा देने की। विदाउट प्रोसेसिंग हम लोग ग्लोबल मार्केट्स को रीच ही नहीं कर सकते हैं, और ऐसे में जितना ये सेक्टर बढ़ेगा उतना हमारा एक्सपोर्ट बढ़ेगा। स्वामी समर्पणानंद वैदिक शोध संस्थानस्य अथ लखनऊ नगरे स्थितस्य उत्तर प्रदेश संस्कृत संस्थानस्य संयुक्ते तत्वावधाने विश्व प्रसिद्धे गुरुकुले प्रभाताश्रमे द्विदिवसीया अखिल भारतीया वैदिक शोध संगोष्ठी समायोजितं गता। शोध संगोष्ठ्याः विषयः आसीत् वैदिक वाङ्मयस्य आलोके पञ्चपरिवर्तन सिद्धान्ताः इति। एतस्यां संगोष्ठ्यां भारतस्य 13 विश्वविद्यालयानां तदीयाङ्गभूतानां महाविद्यालयानाम् अथ शैक्षिक शोधसंस्थानानां विद्वांसः शोधार्थिनः वेदान् राष्ट्रं च आधारत्वेन सन्धार्य कुटुम्बप्रबोधनसमरसता नागरिककर्तव्य पर्यावरण संरक्षणादि विषयान् चिन्तितवन्तः। कार्यक्रमे गुरुकुलस्य कुलाधिपतिः स्वामी विवेकानंद सरस्वती कथितवान् यत् सर्वैः वेदादिशास्त्राणां निरन्तरं स्वाध्यायः कर्तव्यः, राष्ट्रं केन्द्रीकृत्य शोधलेखनादिकार्याणि च कर्तव्यानि। अत्रान्तरे विश्वविद्यालयानां कुलपतयः, संस्कृतविभागस्य अध्यक्षाः अथ शताधिकशोधच्छात्राः उपस्थिताः अभवन्। विदेशवार्तायां तत्र पश्चिमैष्या संघर्षमध्ये संयुक्तराज्यामेरिकादेशेन ईरान् देशमालक्ष्य इतोपि प्रतिबन्धः स्थापितः अस्ति। संयुक्तराज्यामेरिकादेशः इकोनॉमिक डी-डे इत्येतां घोषणामपि तत्र कृतवान्। ईरान् देशस्य वाणिज्यिकसहभागिभ्यः अपि संयुक्तराज्यामेरिकादेशेन तत्र सञ्चेतना प्रदत्ता अस्ति। क्रीडावार्तायां कोलंबो निकष क्रिकेट श्रृंखलायां श्रीलंकादलं विरुध्य प्रबलस्थित्याम् अस्ति भारतम्। अद्य तत्र भवेत् तृतीयदिनस्य स्पर्धा। द्वितीयदिने तावत् प्रथमपाल्यां भारतेन 3,500 धावनाङ्काः समर्जिताः आसन्। तावत् श्रीलंकादलेन क्रीडकद्वयस्य हानिपुरस्सरं 8 धावनाङ्काः एव समर्जिताः आसन्। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।